श्रीगुरुभ्यो नमः। वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ஒன்னாவது அத்தியாயம், நாலாவது பாதம், 16வது அதிகரணம், षोडशम् अधिकरणम्। प्रथमाध्यायस्य चतुर्थे पादे षोडशम् अधिकरणम्। पशवोऽन्ये गवाश्वेभ्यः अपशवो वा इति श्रुतम् अजादिष्वपशुत्वं यत् गुणो वा गुणवादोऽथवास्तु तत् स्तुत्यभावाद् गुणस्तेषु पशुकार्य निषेधनम् अशक्यत्वान् निषेधस्य घटाद्यर्थाभिधायिना पशवो पशुशब्देन प्राशस्त्याभावसाम्यतः लक्ष्यास्तत्र निमित्तं तु प्रशंसैव गवाश्वयोः। इदम् आम्नायते अपशवो वा अन्ये गो अश्वेभ्यः पशवो गो अश्वाः इति। तत्र अजादिषु श्रूयमानं यत् अपशुत्वं तस्य अर्थवादत्वं न संभवति पशुत्व निषेधमात्रेण स्तुतेः अप्रतिभानात्। अत्र गोः एवं अश्वस्य च प्राशस्त्यं बोधनीयम् अस्ति, इयमेव स्थितिः अस्ति। तत्र इदं वाक्यं श्रूयते अपशवः वा अन्ये गो अश्वेभ्यः इति वर्तते। अत्र अपशु शब्दः कान् बोधयति इत्युक्ते अजादीन् बोधयति। तत्पदम् अपशुपदम् अर्थवादः इति सिद्धान्तः। कथम् अर्थवादः भवितुमर्हति? तेन अपशु शब्देन प्राशस्त्यं किमपि न बोध्यते, अतः इदं पदं निषेधकम् इति पूर्वपक्षी कथयति इति स्थितिः अस्ति। पश्यन्तु, अपशवो वा अन्ये गो अश्वेभ्यः पशवो गो अश्वाः इति वाक्यं वर्तते। तत्र अजादिषु श्रूयमानं यत् अपशुत्वं तस्य अर्थवादत्वं न संभवति। सिद्धान्ते तु अर्थवादत्वम् उच्यते, तस्य शब्दस्य स्तुत्यर्थत्वम् उच्यते, तन्नास्ति। कुतः नास्ति? अपशु शब्देन कीदृशः अर्थः बोध्यते इत्युक्ते पशुत्व निषेधः क्रियते इति पूर्वपक्षी कथयति। पशुत्व निषेधमात्रेण अत्र अस्मिन् शब्दे स्तुतिः कापि न बोध्यते, स्तुतेः अप्रतिभानात्। ततः तर्हि निषेधः इति पूर्वपक्षिणा उक्तं। कीदृश निषेधः इत्युक्ते तद्वदति पशुकार्य निषेधरूप गुणः विधीयते। अर्थात् गवा यत् कार्यं कर्तव्यम्, अश्वेन वा यत् कार्यं कर्तव्यम्, अथवा तत्र यत् कार्यं क्रियते तत् पशुमुपयुज्य न कर्तव्यम् इत्यर्थः। ततः पशुकार्य निषेधरूप गुणः विधीयते इति एतावत्पर्यन्तं पूर्वपक्षः सम्यक् गृहीतः वा अधुना? गृहीतः। इतः परं सिद्धान्तिना किं वक्तव्यमस्ति? अपशु शब्दः स्तुत्यर्थः। तत्र अपशु शब्देन किम् अजादयः एव बोध्यन्ते इति वक्तव्यम्। अत्र कश्चन प्रश्नः स्यात्, अजादयः पशवः एव, तत्रापि पशुत्वं वर्तते एव, तर्हि कथम् अपशु शब्देन अजादीनां किम् उपस्थितिः भवितुमर्हति? तत्रापि पशुत्वम् अस्ति किल, अजादिष्वपि पशुत्वं वर्तते।
लोके तथैव किल व्यवहारः। अजः अयं पशुः, पशुः इत्युक्ते प्राणिः। अस्माभिः पशुः इति प्राणी इति प्रान्तीयभाषया उच्यते किल, प्राणिः इति। तदेव अत्र पशुः इति शब्देन उच्यते, न केवलं गौः। अर्थः गृहीतः वा? तर्हि गृहीतः। अजादिषु अपि पशुशब्दप्रयोगः वर्तते, तत्रापि पशुत्वमस्ति। एवं स्थिते कथम् अपशुशब्देन ते बोध्यन्ते इति वक्तुं शक्यते इति प्रश्नः तिष्ठति। तस्य उत्तरं सिद्धान्तिना वक्तव्यं वर्तते। पश्यन्तु, अजादि पशुविधि वैयर्थ्य प्रसंगेन निषेद्धुम् अशक्यत्वात्। आदौ कश्चन विषयः उच्यते, पूर्वपक्षिणा किम् उक्तम्, अत्र निषेधः क्रियते। कस्मिन् विषये निषेधः इत्युक्ते, कवा कर्तव्ये कार्ये पशोः निषेधः। पशोः इत्युक्ते अजादीनां निषेधः इति उक्तं तेन। तथा कर्तुं न शक्यते। कुतः? वेदे एव अजादीनां विधिः अस्ति द्रव्यत्वेन। तर्हि निषेधः अत्र न अंगीकर्तव्यः इति सिद्धान्ती कथयति। अजादि पशु विधि वैयर्थ्य प्रसंगेन, अर्थात् अजादीनां विधायकानि वाक्यानि यानि वर्तन्ते तेषां वैयर्थ्यं स्यात्। कुतः? भवता पूर्वपक्षिणा किम् उच्यते, निषेधः क्रियते इत्युच्यते। तर्हि तानि सर्वाण्यपि विधिवाक्यानि व्यर्थानि भवेयुः। अतः निषेधः अत्र न वक्तव्यः इति सिद्धान्तिनः अभिप्रायः। अजादि पशु विधि वैयर्थ्य प्रसंगेन निषेद्धुम् अशक्यत्वात्। तर्हि अपशु शब्देन किम् उच्यते? निषेधः नास्ति। किम् उच्यते इत्युक्ते, अपशु शब्दः पशु व्यतिरिक्तं घटादि पदार्थ जातम् अभिदधाति। अत्र आदौ इदम् अवगन्तव्यम्, अपशु शब्दः अजादीनेव बोधयति। तत् कथम् इति प्रतिपादनम् अधुना आरब्धम्। कथं? पश्यन्तु, अपशु शब्दः साक्षात् अजादीन् न बोधयति, न बोधयितुं शक्नोति च। कुतः? पशुत्वं तत्रापि अस्ति इति कृत्वा। तर्हि कथं तत्र अपशु शब्द व्यवहारः इति चेत्, पश्यन्तु, अपशु शब्दः पशु व्यतिरिक्तं घटादि पदार्थ जातम् अभिदधाति। आदौ अपशु शब्दस्य अर्थः कः इति पृष्टे किं वक्तव्यं? घटादयः, न पशवः, घटादयः ये वर्तन्ते अचेतनाः, ते एव अपशु शब्दस्य अर्थाः भवन्ति इति आदौ स्वीकर्तव्यम्। तत् कथं स्वीकर्तुं शक्यते? अपशु शब्देन घटादीनां कथं ग्रहणं? पश्यन्तु, रामात् अन्यः इत्युक्ते लक्ष्मणः गृह्यते, भरतः गृह्यते, अन्यः कोऽपि मनुष्यः गृह्यते इति चेत् समीचीनं। रामादन्यः इत्युक्त्वा घटः एव सः इति वक्तुं शक्यते वा? कुतः? तद्भेदः यत्र उच्यते, तत् भेदप्रतियोगी यः अस्ति तद्गत धर्ममादाय किञ्चित् चिन्त्यते। रामादन्यः इत्युक्ते अन्यः कश्चन मनुष्यः भवति इत्येव युक्तं भवति। तद्वत् प्रकृतस्थले अपशुः इत्युक्ते पशुभिन्नः, अर्थात् गवाश्वभिन्नः इति भवतु। कश्चन इत्युक्ते घटादिः कथं भवितुमर्हति इति चेत् तत्र एवम् अर्थः अस्माभिः स्वीकर्तव्यः। पश्यन्तु, अत्र गौः अश्वः तयोः किल प्राशस्त्यं बोधनीयमस्ति। अतः अपशु शब्देन घटादि ग्रहणे निमित्तं किम् इत्युक्ते, तयोः यत् प्राशस्त्यं वर्तते, तयोः इत्युक्ते गवि एवं अश्वे वा यत् प्राशस्त्यं वर्तते, तादृश प्राशस्त्य अभाववान् अन्यः कश्चन ग्राह्यः। तर्हि तादृश प्राशस्त्य अभाववान् घटादिः अपि भवितुमर्हति। अर्थः गृहीतः वा? गृहीतः। यदि अश्वभिन्नः इति इत्यत्र अश्वः चेतनः प्राणिः, तद्भिन्नः इति स्वीक्रियते चेत् तदानीम् अन्यः कश्चन प्राणी एव भवति। तथा अस्माभिः न क्रियते। अत्र अश्वगत प्राशस्त्यं स्वीकृत्य
तादृशप्राशस्त्य अभाववान् यः अस्ति स एव अन्यः इति शब्देन गृह्यते चेत् तदानीं घटादिः अपि भवितुमर्हति। तदेव वदति सिद्धान्ती अपशु शब्दः पशु व्यतिरिक्तं घटादि पदार्थ जातम् अभिदधाति। तत्र निमित्तं किं स्वीकृतम् अप्राशस्त्यं स्वीकृतं। प्राशस्त्यं तु गवि अश्वे च वर्तते, तदत्र नास्ति इति कृत्वा अपशु शब्देन घटादीनां ग्रहणम्। प्राशस्त्याभाववन्तः ये पदार्थाः तेषां ग्रहणम्। घटादि पदार्थ जातं समूहम् इत्यर्थः। अभिदधाति, कः अभिदधाति? अपशु शब्दः अभिदधाति। तस्मिन् घटादौ गवाश्ववत् प्राशस्त्यं नास्ति। अर्थः गृहीतः वा? गृहीतः। तर्हि तादृश प्राशस्त्याभावः अन्यत्रापि वर्तते। कुत्र वर्तते? घटादौ घटादौ अस्ति। तद्वत् अन्यत्रापि प्राशस्त्यं नास्ति। इत्युक्ते पश्यन्तु, अभिप्रायः कः इत्युक्ते अपशु शब्दः साक्षात् अजादीन् न बोधयितुं शक्नोति। कुतः? अपशु शब्दस्य पशुत्वाभाववान् इत्यर्थः स्वीक्रियते चेत् सः शब्दः अजादीन् बोधयितुं न शक्नोति। कुतः न शक्नोति? तत्रापि पशुत्वं वर्तते। वर्तते इति कृत्वा अतः अपशु शब्दस्य एतादृशः अर्थः स्वीकर्तव्यः गवाश्वगत प्राशस्त्याभाववान् इत्यर्थः स्वीकर्तव्यः आदौ अपशु शब्दस्य। तादृश अर्थः कः भवितुमर्हति इत्युक्ते घटादिः भवितुमर्हति। तद्वदेव प्राशस्त्य अभाववान् यथा घटादिः तद्वत् अजादयः अपि भवितुमर्हति न वा? प्राशस्त्याभाववान् इति अर्थं स्वीकृत्य उच्यते चेत् तर्हि अधुना अपशु शब्दस्य प्रयोगः अजादिषु अपि वक्तुं शक्यते। कथं प्रक्रिया उक्ता इति सम्यक् ज्ञाता वा अधुना? अपशु शब्देन प्राशस्त्याभावं लक्षयित्वा घटादयः तस्य पदस्य अर्थः इति उक्त्वा तादृश प्राशस्त्याभावः अत्रापि वर्तते। अत्रापि इत्युक्ते अजादिषु अपि वर्तते। कुतः? गोः प्राशस्त्यं वर्तते, स्वभावतः वर्तते, क्षीरं यच्छति इत्यादिकम्। एवम् अश्वस्यापि वर्तते, अजादीनां तु नास्ति, स्वभावतः एव प्राशस्त्यं नास्ति तत्र। तर्हि प्राशस्त्याभावः यथा घटादिषु तथा अजादिषु अपि वर्तते। तदेव अत्र सिद्धान्ती कथयति। पश्य அகத்தையும் எடுத்துப்பாளா? அதாவது இப்ப கோ சப்தத்தோட அர்த்தமா இப்ப அஜஹா இருக்காதா அப்படின்னா? अपशु शब्दस्य अर्थः अजः अधुना अजादयः। சரி. अपशु शब्दस्य अधुना अर्थः अजादयः भवितुमर्हन्ति। अपशु शब्दस्य पशुत्वाभावः इत्यर्थः न स्वीकर्तव्यः, तदानीं तु न संगच्छेत। परन्तु अपशु शब्दस्य गवाश्वगत प्राशस्त्य अभाववान् इत्यर्थः स्वीकर्तव्यः। अहं पंक्तिं पठामि, क्वापि संशयः अस्ति चेत् पृच्छन्तु पुनः। तस्मिन् घटादौ गवाश्ववत् प्राशस्त्यं नास्ति। तत्र यथा प्राशस्त्यं वर्तते तद्वत् अत्र नास्ति। सोऽयं प्राशस्त्य अभावः, घटगत प्राशस्त्य अभावः। इदं किमर्थं घटादिषु प्राशस्त्याभावं प्रदर्श्य तादृश प्राशस्त्याभाववान् अजादिः इति उच्यते? साक्षादपि वक्तुं शक्यते। इति चेत् पश्यन्तु, क्वचित् प्रसिद्धिः प्रदर्शनीया। अपशु शब्दस्य प्राशस्त्याभाववान् अर्थः सः कः? अजादिः। तद्वान् इति तादृश प्राशस्त्याभावान् अभाववान् अजादिः अपि इति क्वचित् प्रसिद्धिं प्रदर्श्य तद्वद् अत्रापि प्राशस्त्यं नास्ति इत्युच्यते।
पश्यन्तु तस्मिन् घटादौ गवाश्ववत् प्राशस्त्यं नास्ति सोऽयं प्राशस्त्याभावः अजादिषु पशुषु अस्ति इत्यनेन अभिप्रायेण पशवः एव सन्तः अपि इत्युक्ते तत्र अजादिषु पशुत्वं वर्तते चेदपि अधुना अपशुशब्देन व्यवहारः अजादीनां सम्यक् अर्थः गृहीतः वा पश्यन्तु पंक्तिं पश्यन्तु प्राशस्त्याभावः अजादिषु पशुषु अस्ति इत्यनेन अभिप्रायेण पशवः एव सन्तः अपि इत्युक्ते पशुत्वं तत्र वर्तते चेदपि अजादयः घटादिसाम्यात् घटादिसाम्यात् इत्युक्ते कस्मिन् अंशे साम्यम् अप्राशस्त्यम् इत्युक्ते सम्यक् प्राशस्त्याभावेन साम्यम् तदेव अत्र उक्तं घटादिसाम्यात् अपशुशब्देन लक्ष्यन्ते एतावता सिद्धान्तिना वक्तव्यः विषयः उक्तः कथम् अपशुशब्दस्य अजादिषु प्रयोगः इति निरूपितम् अत्र अपशुशब्दस्य अजादिषु व्यवहारः कृतः किल तत्र किं निमित्तम् इत्युक्ते प्राशस्त्यमेव निमित्तम् इति कथयति किञ्चित् प्राग् यद्यदुक्तं तत्सर्वम् एकवारं स्मारयति पूर्ववैलक्षण्यं प्रदर्शनार्थं वैलक्षण्यं प्रदर्शयितुम् इदमुच्यते पश्यन्तु पूर्वत्र यजमानकार्यसिद्धिः यजमानः प्रस्तरः इत्यत्र यजमानकार्यकारित्वं प्रस्तरे इति कृत्वा पूर्वत्र यजमानकार्यसिद्धिः अनन्तरम् आग्नेयो वै ब्राह्मणः इत्यत्र आग्नेये मुखजन्यत्वम् आदित्यो यूपः इत्यत्र आदित्यवत् तेजस्वित्वं च कुत्र आसीत् यजमानादि शब्दानां प्रस्तराद्यर्थेषु प्रवृत्तिनिमित्तम् आसीत् तत्र प्रवृत्ति फलं किं प्रस्तरादि प्रशंसा यजमान प्रस्तरः इत्यत्र यजमानकार्यकारित्वं निमित्तं तस्य फलं किम् इत्युक्ते यजमानशब्दस्य प्रस्तररूप अर्थे प्रयोगे कृते प्रयोजनं किम् इत्युक्ते प्रशंसा तदेव अत्र उक्तं तत् प्रवृत्तिफलं प्रस्तरादि प्रशंसा इह अपशुशब्दस्य अजादिषु प्रवृत्तौ किं निमित्तम् इत्युक्ते गवाश्वयोः प्रशंसा एव निमित्तम् अत्र अजादिषु अपशुशब्दस्य प्रयोगः कृतः किल कथं तत्र निमित्तं किम् इत्युक्ते गवाश्वगत प्राशस्त्य अभाववान् कः अजादिः तर्हि पशुत्ववती पदार्थे अजादिषु अपशुशब्दस्य प्रयोगे निमित्तं किम् उक्तं तत्र पशुत्वाभावः निमित्तं वा प्राशस्त्याभावः निमित्तं तर्हि निमित्तम् अत्र पूर्वापेक्षया विलक्षणम् पूर्वं तत्कार्यकारित्वम् आसीत् अनन्तरम् एकमुखप्रभवत्वम् आसीत् तद्गत तेजस्वित्वम् आसीत् इत्येवं निमित्तं भिन्नं भिन्नम् अत्र किं निमित्तं प्राशस्त्यमेव निमित्तं भवतु फलं किम् अपशुशब्दस्य अजादिषु प्रयोगेन फलं किम् अस्ति इति चेत् गवाश्वादीनां प्रशंसा एव फलम् अस्माभिः लोकेऽपि व्यवहारः क्रियते किल पश्यन्तु रामः श्रेष्ठः इति वक्तव्यः तदानीम् अस्माभिः किं क्रियते लक्ष्मणः तादृशः समर्थः नास्ति इति किञ्चित् उच्यते अस्माकं तात्पर्यं कुत्र लक्ष्मणस्य निन्दा कर्तुं तात्पर्यं नास्ति निन्दायाम् अस्माकं तात्पर्यं नास्ति रामस्य स्तुतिः या वर्तते तस्यामेव अस्माकं तात्पर्यं तद्वद् प्रकृतस्थले अपि अपशवः इति उच्यन्ते अजादयः परन्तु तेषां निन्दायाम् अस्माकं तात्पर्यं नास्ति कुत्र प्रयोजनम् अस्माकं किं प्रयोजनं वर्तते अजादीनाम् अपशुशब्देन व्यवहारं कृत्वा किं लभ्यते अस्माकं तेषां निन्दा वा तन्नापेक्षितं किम् अपेक्षितमस्ति एतेषां गवाश्वादीनां प्रशंसा अपेक्षिता
अर्थः गृहीतः वा? तर्हि अत्र गृहीतः न। अत्र अपशुशब्देन अजादीनां व्यवहारं कृत्वा किं लब्धं, प्रयोजनं किम् इत्युक्ते गवाश्वयोः प्राशस्त्यमेव अत्र फलम्। अत्र निमित्तमपि प्राशस्त्यं, फलमपि प्राशस्त्यमेव। तदेव अत्र उच्यते। पश्यन्तु, इह अपशुशब्दस्य अजादिषु प्रवृत्तौ गवाश्वयोः प्रशंसा एव निमित्तं फलञ्च। अन्यः कश्चन विषयः उच्यते। स्तुतिः द्विविधा भवति लोके इति। कथमिति पश्यन्तु। द्विप्रकारा हि प्रशंसा भवति लोके। कथं? वस्तुनि विद्यमानः गुणोत्कर्षः एकः प्रकारः, अर्थात् स्वभावतः तस्मिन् वस्तुनि कश्चन गुणः भवत्येव। तादृशः तादृशः कश्चन प्रकारः। अनन्तरं तावकेन शब्देन सम्पादितः गुणोत्कर्षः अपरः प्रकारः। इत्युक्ते तत्र अस्ति न वा तदन्यत्, शब्देन अस्माभिः तत्र अस्ति इत्युच्यते। तादृशः गुणोत्कर्षः अपरः। अत्र गवाश्वयोः कथं वर्तते इत्युक्ते गवाश्वयोः अजादिभ्यः उत्कर्षः लोकसिद्धः। यः लोकसिद्धः वस्तुतः विद्यमानः स्वभावः उत्कर्षः, स एव अत्र निमित्तं। तदेव प्राशस्त्यम् अत्र निमित्तं वर्तते। उत्कर्षः एव अत्र निमित्तं वर्तते। अजादयः स्वभावतः पशवः अपि सन्तः गवाश्वौ प्रति अपशवः सम्पन्नाः अधुना। इत्युक्ते वस्तुतः पशुत्वं वर्तते, अथापि अपशुत्वम् अधुना उच्यते। किम् अपेक्षया? गवाश्वापेक्षया। लौकिकरीत्या अहम् एकम् उदाहरणं वदामि। कश्चन 60 अङ्कान् प्राप्तवान् इति चिन्तयतु। तेन सम्यगेव उत्तीर्णता प्राप्ता, अथापि अन्यः कश्चन 100 अङ्कान् प्राप्तवान् इति चिन्तयतु। वयं किं ब्रूमः? अनेन यत् पठितं तदेव पठनम् इत्युक्ते। पठनम् इत्युक्ते तदेव इत्युच्यते। तर्हि अन्येन न पठितं वा? तथा न। प्रकृष्टतया अनेनैव पठितम्। अन्यत् पठनमेव व्यर्थम् इत्यपि कदाचित् उच्यते। पठनम् इत्युक्ते ईदृशमेव भवेत्। अन्यत् सर्वं पठनं व्यर्थमेव इति उच्यते। तावता तत्र पठनं समीचीनं नास्ति इति न, परन्तु एवं व्यवहारः क्रियते। तद्वदेव अत्रापि व्यवहारः। इत्युक्ते 60 अङ्कान् यः प्राप्तवान् अस्ति तस्य पठनं समीचीनमेव नास्ति, तत् पठनमेव नास्ति इति कथं व्यवहारः? किम् आदाय इत्युक्ते 100 अङ्कम् आदाय तदपेक्षया अनेन न्यूनं सम्पादितम् इति कृत्वा तथा व्यवहारः। तावता अनेन किमपि न पठितम् इति न। एवं व्यवहारः अस्माभिः क्रियते किल। अत्यन्तम् उत्कृष्टं किञ्चित् दृष्ट्वा तदपेक्षया एतत् सर्वं व्यर्थम् इति व्यवहारः लोके क्रियते। तद्वत् अत्रापि अजातयः स्वभावतः पशवः अपि सन्तः गवाश्वौ प्रति अपशवः अधुना सम्पन्नाः, अर्थात् प्राशस्त्याभाववन्तः सम्पन्नाः इत्यर्थः। ईदृशः गवाश्वयोः महिमा इति स्तुतिफलम्। तस्मात् अपशवो वै इत्यर्थवादः। अपशवो वा इति अर्थवादः एव, न निषेधः इति उक्तम्। एतादृशानि बहूनि वाक्यानि वर्तन्ते, तानि अत्र निरूप्यन्ते। अयमेव न्यायः उदाहरणान्तरेपि योजनीयः। कुत्र? अयज्ञो वा एषयो सामा इति वर्तते। इत्युक्ते यस्मिन् कर्मणि साम न वर्तते सः तत्कर्म यज्ञशब्देनैव न व्यवहर्तुं योग्यः, तत्कर्म नैव योग्यं भवति इत्युक्ते सः अयज्ञः इत्येव उच्यते। तर्हि पश्यन्तु, वेदे एव क्वचित् सामादि न विहितं वर्तते, साम न विहितं। तादृशस्थले किं तत् कर्मेव न भवति वा? सः यागः एव न भवति वा? किम् अपेक्षया इत्युक्ते यस्मिन् कर्मणि साम वर्तते तदपेक्षया इदं कर्म अग्निहोत्रम् इति चिन्तयतु। तत्र तु किमपि साम न विहितं। सः यागः न, सः होमः न भवति वा तावता?
तत् कर्मैव नास्ति वा, धर्मः एव नास्ति वा इति चेत् तथा न। यस्मिन् कर्मणि सामविहितं वर्तते तदपेक्षया इदं कर्म किञ्चित् निकृष्टम् इत्यर्थः। तत्रापि अस्य असाम्मणः कर्मणः निकृष्टतां बोधयितुम् इदं वाक्यं न प्रवृत्तं, किन्तु यत्र साम अस्ति तस्य कर्मणः प्राशस्त्यं बोधयितुमेव प्रवृत्तं। न हि निन्दान्यायः इत्युच्यते। निन्दा निन्दितुं न प्रवृत्ता, यद् वर्तते यद् विहितं वर्तते तस्य स्तुत्यर्थं। पश्यन्तु, अयज्ञो वा एषयो साम इत्येकम् उदाहरणम्। अनन्तरम् असत्रं वा एतत् यत् अछन्दोमम् इति अपरम् उदाहरणम्। पश्यन्तु, अग्निहोत्र दर्शपूर्णमासादिः यज्ञः अपि यज्ञव्यवहारः तत्रापि वर्तते। सामहीनत्वात् अयज्ञः भवति। ईदृशः साम्नः महिमा इति साम्नः महिमानं बोधयितुम् इदं वाक्यं प्रवृत्तं। न तु तावता अग्निहोत्रस्य निन्दां कर्तुं दर्शपूर्णमासस्य वा सामरहितस्य कर्मणः निन्दां बोधयितुम् इदं वाक्यं न प्रवृत्तं। तस्य स्तुत्यर्थं, साम्नः स्तुत्यर्थम्। एवमेव असत्रं वा एतत् अछन्दोमम् इति वर्तते। इत्युक्ते छन्दोमः इति शब्दः वर्तते। यथा वा अस्माभिः ज्योतिः इति स्तोमानां नाम उक्तं, तद्वत् छन्दोमः इति वर्तते। तत्र अत्रैव विवरणं कृतं। पश्यन्तु, छन्दोम शब्देन चतुर्विंशः, चतुश्चत्वारिंशः, अष्टाचत्वारिंशः इत्येते त्रयः स्तोमाः उच्यन्ते। यथा वा त्रिवृत्, पंचदश, सप्तदश, एकविंश इत्यादीनां ज्योतिः इति संज्ञा वर्तते। तद्वत् एतेषां स्तोमानां छन्दोमाः इति संज्ञा वर्तते। अक्षर संख्या साम्येन गायत्री तृष्टुप् जगति छन्दोभिः मीयमानत्वात्। छन्दोम इति शब्दस्य कथं व्युत्पत्तिः इति चेत् अत्र पश्यन्तु, स्तोम संख्या कति वर्तते? 24। इत्युक्ते गायत्री छन्द संख्या समान संख्यया अत्र मानम् इत्युक्ते अलवु इत्युच्यते किल, तत् 24 संख्या वर्तते इति कृत्वा तादृश गायत्री छन्द समसंख्याक संख्यावत्वम् अत्र वर्तते। तद्वदेव 24 तृष्टुप् छन्दसि विद्यमान संख्या सामान्यम् अत्रापि वर्तते। एवम् 48 इत्येते त्रयः स्तोमाः उच्यन्ते। अक्षर संख्या साम्येन गायत्री तृष्टुप् जगति छन्दोभिः मीयमानत्वात् तेषां च विष्टुतिः गानप्रकारः सामब्राह्मणे द्रष्टव्याः। अतः सत्रमपि सत्रयागः एव, परन्तु असत्रम् इत्युच्यते। कथं? तत्र छन्दोमाः न वर्तन्ते इति कृत्वा सत्रमपि 14 रात्रादिकं छन्दोमरहितत्वात् असत्रं भवति। तर्हि अत्र असत्र व्यवहारः कथं? प्राशस्त्याभावमादाय, अर्थात् यस्मिन् सत्रे छन्दोमाः वर्तन्ते तत् कर्म सत्रं प्राशस्त्ययुतं भवति। इदं तु तादृश प्राशस्त्यवत् कर्म न भवति इति कृत्वा असत्रमिति व्यवहारः। अतः सत्रमपि 14 रात्रादिकं छन्दोमरहितत्वात् असत्रं भवति। ईदृश छन्दोमानां महिमा इत्येवं स्थावकत्वात् अर्थवादत्वम्। अयं विषयः सम्यक् गृहीतः वा? श्लोकाः पठ्यन्ते। पशवः अन्ये गवाश्वेभ्यः अपशवो वा इति श्रुतं। विषयवाक्यस्य निर्देशः। अजादिषु अपशुत्वं यत् प्रयोगः, शब्दस्य प्रयोगः वर्तते तत् गुणः, गुणवादः अथवा अस्तु तत् इत्युक्ते तत्र गुणः विधीयते। गुणः इत्युक्ते प्रतिषेधः अथवा अर्थवादः इति संशयः। तत्र पूर्वपक्षः उच्यते
स्तुत्यभावात् गुणः कीदृशः गुणः इत्युक्ते पशुकार्यनिषेधरूपगुणः विधीयते इति स्तुत्यभावात् गुणः तेषु कथं पशुकार्यनिषेधनं तादृशगुणः विधीयते इत्यर्थः कुतः अशक्यत्व एतावत्पर्यन्तं पूर्वपक्षः इतः परं सिद्धान्तः अशक्यत्वात् निषेधस्य अशक्यत्वात् कुतः वेदे एव अजादयः विहिताः वर्तन्ते अंगत्वेन तत्र तत्र तेषां वाक्यानां वैयर्थ्यापत्तिः स्यात् अतः घटाद्यर्थाभिधायिना पशवः अपशुशब्देन पश्यन्तु घटाद्यर्थाभिधायिना अपशुशब्देन अपशुशब्देन इत्यस्य विशेषणं घटाद्यर्थ अभिधायिना घटाद्यर्थाभिधायिना अपशुशब्देन पशवः उच्यन्ते इत्यर्थः कथं तत्र उभयोः साम्यं किम् इत्युक्ते प्राशस्त्याभावसाम्यतः घटादिषु अपि प्राशस्त्याभावः वर्तते एवं अजादिषु अपि लक्ष्यास्तत्र लक्ष्याः लक्षणया बोध्याः इत्यर्थः अजादयः निमित्तं तु तत्र प्रशंसा एव कुत्र विद्यमान प्रशंसा गवाश्वयोः विद्यमान प्रशंसा एव निमित्तम् इत्यर्थः अग्रिमम् अधिकरणम् अथ सप्तदशं भूमा अधिकरणम् भूमा इत्युक्ते बाहुल्यम् इत्यर्थः अत्र श्लोकाः वर्तन्ते सृष्टिरुपदधातीति ये मन्त्रा सृष्टिलिङ्गकाः विधेयास्ते गुणत्वेनावादो वात्र गुणे विधिः आख्यातेनाभिसंबन्धात् अविध्यन्तरयो गतः लिंग प्रकरण प्राप्तेः मंत्राणां विध्य संभवात् ताननुज्येष्टकाधानं विदध्यात् स्तोष्यते यतः यथा सृष्टेत्यनेनातः सृष्टिरित्यर्थवादगीः एकयास्तु वतेत्यादौ मंत्रसंघे क्वचिन्न हि सृष्टिशब्दस्तथाप्युक्तिः सृष्टिशब्देन भूमतः पश्यन्तु अग्निचयने श्रूयते किं श्रूयते सृष्टिः उपदधाति इति वाक्यं श्रूयते अत्र सृष्टिशब्दोपेताः मन्त्राः यासाम् इष्टकानाम् उपधाने विद्यन्ते ताः इष्टकाः सृष्टयः उच्यन्ते पश्यन्तु अत्र चयन प्रकरणे इदं पठितम् अत्र चयनकाले इष्टकानाम् उपधानं तत्र चिति मध्ये प्रथमः प्रकारः इति सर्किल् इति उच्यते किल स्टेप्स् तत्र सोपानवत् भवति चिन्तयतु आवलिव येन केनापि शब्देन वक्तुं शक्यते तत्र स्थापनं मन्त्रवत् विहितम् उपधानं स्थापनं तत्र पश्यन्तु किमुक्तं यासाम् इष्टकानाम् उपधाने विद्यन्ते यासाम् इष्टकानाम् उपधान काले सृष्टिपदघटित मन्त्राः विहिताः तत्र चितिः इति उच्यते शब्दः तत्र श्रौतप्रयोगे अयमेव शब्दः उपयुक्तः चितिः इति मध्यमचितिः पञ्चमचितिः इत्येव उच्यते तत्र मन्त्रयुक्तानाम् इष्टकानां किमुच्यते तत्र नियमः वर्तते अस्यामेव चितौ मन्त्रयुक्तानाम् इष्टकानाम् उपधानं यां वै काञ्चन ब्राह्मणवती इत्यादि वाक्यानि वर्तन्ते एतादृश मन्त्ररहितानाम् इत्युक्ते यासाम् इष्टकानाम् उपधाने मन्त्रः कोऽपि नास्ति तेषां तु अन्यत्र चितौ स्थापनमिति नियमाः वर्तन्ते तदादाय अत्र विवरणं क्रियते सृष्टिशब्दोपेताः मन्त्राः यासाम् इष्टकानाम् उपधाने विद्यन्ते ताः इष्टकाः सृष्टयः इत्युच्यन्ते सृष्टयः इति शब्दः कं पदार्थं बोधयति इत्युक्ते इष्टकां बोधयति कीदृशीम् इष्टकां बोधयति इत्युक्ते या
इष्टका मंत्रवत् उपधीयते स्थाप्यते सा इष्टका सृष्टिशब्देन उच्यते। अर्थः गृहीतः वा? गृहीतः। सृष्टिशब्दोपेता मंत्रः यासाम् इष्टकानाम् उपधाने विद्यन्ते ताः इष्टकाः सृष्टयः इत्युच्यन्ते। तत्र व्याकरण प्रमाणं प्रदर्शयति। सृष्टिमान् आसाम् उपधानः मन्त्रः इति विगृह्य इति उक्त्वा तद्वान् आसाम् उपधानः एकं सूत्रं वर्तते। तद्वान् आसाम् उपधानो मन्त्रः इति इष्टकासु लुक्चमतोः इति सूत्रम्। तत्र किं विहितम् इत्युक्ते सृष्टिमान् इति वर्तते किल, तद्वत् वर्चस्वान् तेजस्वान् इत्येवं भवति। अर्थात् उपधानः इत्युक्ते एतादृश शब्दवान् इष्टिप्रकाशकः यः मन्त्रः सः उपधान मन्त्रः इत्युच्यते। मन्त्रस्य संज्ञा पश्यन्तु, सृष्टि इति पदमस्ति किल, तादृश सृष्टिपदवान् यः मन्त्रः, किञ्च सः मन्त्रः कीदृशः, उपधाने उपधानप्रकाशकः उपधानम् यदस्ति इष्टकानाम् उपधानं तत् प्रकाशकश्च भवेत् चेत् तस्य मन्त्रस्य कीदृशी संज्ञा भवति, सृष्टिमान् वर्चस्वान् इत्येवं भवति व्यवहारः। अर्थः गृहीतः वा? कथं व्यवहारः इति। सृष्टिमान् इति कस्य संज्ञा वर्तते, मन्त्रस्यैव नाम। मन्त्रस्यैव नाम। अतएव अहं वदामि सृष्टिमान् उपधान मन्त्रः इत्यर्थः। वर्चस्वान् इत्युक्ते वर्चस् इति शब्दघटितः मन्त्रः इत्यर्थः। सम्यक् अर्थः गृहीतः वा अधुना? अधुना गृहीतः। सृष्टिमान् आसाम् उपधानः मन्त्रः इति विगृह्य तद्वान् आसाम् उपधानः, उपधानः इत्युक्ते मन्त्रः इत्यर्थः। तद्वान् इत्युक्ते तत्र तच्छब्देन यत्र यत्पदघटितः मन्त्रः वर्तते सः शब्दः स्वीकर्तव्यः इत्युक्ते पश्यन्तु, अधुना सृष्टिपदघटितः मन्त्रः अस्ति इति चेत् तत्पदेन सृष्टिशब्दः गृहीतव्यः। वर्चस्वान् इत्यत्र तद्वान् इत्यत्र तत्पदेन वर्चस् शब्दः स्वीकर्तव्यः। तद्वान् वर्चस्वान् सृष्टिमान् इत्यर्थः। तद्वान् आसाम् उपधानः इत्यादि व्याकरण सूत्र सिद्ध प्रक्रियया तन्निष्पादनात् शब्द निष्पादनात् इत्यर्थः। तर्हि पश्यन्तु, अत्र इतः परमे वक्तव्यः विषयः अस्ति, सृष्टिशब्दोपेताश्च उपधान मन्त्राः एकयास्तुवत इत्यस्मिन् अनुवाके यजुर्वेदे समाम्नाताः वर्तन्ते। 17 मन्त्राः वर्तन्ते। सृष्टिपदघटिताः मन्त्राः बहवः वर्तन्ते, तदघटिताश्च मन्त्राः वर्तन्ते। तस्मिन् अनुवाके 17 मन्त्राः वर्तन्ते इति ज्ञातव्यम्। तत्र पश्यन्तु, ब्रह्मा सृज्यत भूतान्यसृज्यन्त इत्यादिना सृजति धातोः तेषु प्रयुक्तत्वात् एतेषु मन्त्रेषु अस्मिन् अनुवाके पठितेषु मन्त्रेषु सृजपद घटितत्वम् अस्ति। मन्त्राणां सृजपद घटितत्वं वर्तते। ते मन्त्राः एतेषां मन्त्राणामेव सृष्टिमान् इति संज्ञा वा? एतेषां मन्त्राणां सृष्टिमान्। एवं सृष्टिमन्तः एते मन्त्राः। अत्रैव संशयः। कुतः संशयः इत्युक्ते 17 मन्त्रेषु सर्वत्र सृष्टिपदघटितत्वं नास्ति। अत एव कथं सृष्टिमान् इति शब्दपदव्यवहारः अत्र सम्भवति न वा इत्येव विचारः। अग्रे विचारः तदेव भविष्यति। ते मन्त्राः, पश्यन्तु अग्रे भवतां पृष्टस्य उत्तरं। ते मन्त्राः अत्र सृष्टिशब्देन उपधाने गुणत्वेन विधीयन्ते इति पूर्वपक्षी कथयति। अत्र
सृष्टिः उपदधाति इति वाक्यमस्ति किल। सृष्टिः इत्यत्र सृष्टिपदघटिताः एते मन्त्राः उपधान अंगत्वेन विधीयन्ते इति पूर्वपक्षी कथयति। सृष्टिशब्देन तर्हि किम् उच्येत? पूर्वपक्षिणा सृष्टिः उपदधाति इत्यत्र वाक्यार्थः पूर्वपक्षिणा एवं वर्ण्यते। किमिति? उपधान उद्देशेन सृष्टिपदघटिताः मन्त्राः विधीयन्ते। ऐन्द्रिया गार्हपत्यम् उपतिष्ठते इत्यत्र गार्हपत्य उपस्थानाङ्गत्वेन ऐन्द्रियऋक् यथा विहिता तद्वत् अत्र सृष्टिपदघटितमन्त्राः उपधान अङ्गत्वेन विधीयन्ते इति कः कथयति? पूर्वपक्षी कथयति। सृष्टि शब्दस्य प्राशस्त्यं न अर्थः अत्र, किन्तु विधानमेव गुणः अत्र मन्त्रः विधीयते इति सः कथयति। मन्त्राः अत्र सृष्टिशब्देन उपधाने गुणत्वेन विधीयन्ते। कुतः? उपदधाति इत्यनेन आख्यातेन अभिसम्बन्धात् सृष्टिः उपदधाति इत्यत्रैव किल अन्वयः। अतः सृष्टिपदघटितमन्त्राः अत्र विधीयन्ते। सिद्धान्ते तु सृष्टिशब्देन प्राशस्त्यं बोध्यते इति वक्तव्यमस्ति। तत् खण्ड्यते पूर्वपक्षिणा। न च अर्थवादत्वम् अस्य सम्भवति। कुतः? विध्यन्तरेण सह एकवाक्यत्वाभावात्। पश्यन्तु, अत्र सृष्टिः उपदधाति इत्यत्र सृष्टिशब्दः प्राशस्त्यं बोधयति इति कदा वक्तुं शक्यते? यदा इदं वाक्यं विधिवाक्यान्तरेण सह एकवाक्यताम् आपन्नं चेत्। इदमेव वाक्यं वाक्यान्तरेण न सम्बद्धं चेत् कथम् अत्र एकवाक्यता भवितुमर्हति? अन्यस्य प्राशस्त्यं बोधयितुं वा प्रभवति? कथं प्रभवति? नैव प्रभवति इत्यर्थः। अर्थः गृहीतः वा? न गृहीतः। न गृहीतः वा गृहीतः वा? सम्यक् न श्रुतम्। गृहीतः। न च अर्थवादत्वम् अस्य सम्भवति। न च इति खण्डनम्। अर्थवादत्वम् अस्य न सम्भवति। कुतः? विध्यन्तरेण सह एकवाक्यत्वाभावात्। तर्हि सिद्धान्तेन किं कर्तव्यमस्ति? विध्यन्तरेण सह एकवाक्यता अस्य प्रदर्शनीया। एवं सृष्टिशब्देन प्राशस्त्यं कथं बोध्यते इत्यपि प्रदर्शनीयम्। तद्वयम् अधुना प्रदर्श्यते। पश्यन्तु। अग्निचयन प्रकरणे पठितत्वात्। अत्र आदौ सिद्धान्ती किं कथयति? पूर्वपक्षिणा किम् उक्तं? सृष्टिः उपदधाति इत्यत्र उपधानोद्देशेन सृष्टिमन्त्राः गुणत्वेन विधीयन्ते इत्युक्तं। तन्नापेक्षितमिति कथयति सिद्धान्ती। कुतः? प्रकरणादेव एतेषां मन्त्राणाम् उपधान अङ्गत्वं ज्ञातम्। पुनः उपधानाङ्गत्वं बोधयितुम् इदं वाक्यं नापेक्षितम्। कुतः? प्रकरणादेव तद् लब्धमिति कृत्वा। अतः तदादौ खण्डयति सिद्धान्ती। अग्निचयन प्रकरणे पठितत्वात् तेषां मन्त्राणां सामान्यतः चयन संबन्धः अवगम्यते एव। विशेष संबन्धः सृजति लिंगात् अवगन्तव्यः। तथा सति प्राप्तत्वात् न ते मन्त्राः अत्र विधीयन्ते। अत्र विधिः इति पूर्वपक्षिणा उक्तं किल, तन्नापेक्षते। प्रकरणादेव तल्लभ्यते इति कृत्वा। तर्हि किं क्रियते? किन्तु तान् मन्त्रान् अनूद्य इष्टकोपधानं विधीयते। अर्थात् सृष्टिशब्देन मन्त्राः अनुद्यन्ते। सृजपदघटित मन्त्राः अनुद्यन्ते। अनुद्य उपधानं तत्र विधीयते। सृष्टिशब्देन अनुवादस्तु वक्ष्यमान अर्थवादोपपत्त्यर्थात्। तदानीं कश्चन प्रश्नः भवेत्, इदं तु वाक्यं वाक्यान्तरेण सम्बद्धम् एकवाक्यतापन्नं नास्ति इति पूर्वपक्षिणा उक्तं किल। तस्य उत्तरं वदति, तथा नास्ति। वाक्यान्तरेण अस्य सम्बन्धः एकवाक्यता वर्तते। कथं? तद्वदति। सृष्टिशब्देन अनुवादस्तु प्रकृतवाक्ये सृष्टिः उपदधाति इत्यत्र सृष्टिशब्देन अनुवादः क्रियते उक्तं किल। तत् कथं
कुत्र प्राप्तस्य अत्र अनुवादः क्रियते इति चेत् वदति सृष्टिशब्देन अनुवादस्तु वक्ष्यमान अर्थवादोपपत्त्यर्थः। कथं किमर्थम् अत्र अनुवादः क्रियते? यथा सृष्टमेवावरुन्धे इति हि वक्ष्यमाणः अर्थवादः। तत्र अर्थवादसिद्ध्यर्थम् अत्र सृष्टिपदेन मन्त्राः अनुद्यन्ते। पश्यन्तु, यदि विधिवाक्ये अत्र सृष्टिः उपदधाति इति वाक्ये सृष्टिशब्देन मन्त्राः न अनुद्यन्ते चेत्, सम्यक् पश्यन्तु, पूर्वपक्षे उपधानोद्देशेन मन्त्राः विधीयन्ते इत्युक्तम्। उपधानम् अनुद्यते, विधीयते मन्त्राः विधीयन्ते। सम्यक् गृहीतं वा? पूर्वपक्षे। सिद्धान्ते तु तथा नास्ति। सृष्टिपदेन मन्त्राः अनुद्यन्ते, उपधानं विधीयते। सम्यक् गृहीतं वा? भेदः कः अस्ति इति? अत्रैव संशयः, सृष्टिशब्देन किमर्थम् अनुवादः क्रियते इति। இந்த இடத்துல பிரயோஜனம் என்னன்னு புரியுது. अग्रे भविष्यति। फलभेदः कः इति अग्रे निरूपयिष्यति। अधुना विचारः एव किल प्रवर्तते। पश्यन्तु, किन्तु तान् मन्त्रान् अनूद्य इष्टकोपधानं विधीयते। सृष्टिशब्देन अनुवादस्तु वक्ष्यमान अर्थवादोपपत्त्यर्थः। यथा सृष्टमेवावरुन्धे इति हि वक्ष्यमानः अर्थवादः। यदि विधिवाक्ये विधिवाक्ये मन्त्राणाम् अनुवादकः सृष्टिशब्दः न स्यात्, इत्युक्ते पूर्वपक्षरीत्या अनुवादकः नास्ति सः शब्दः, किन्तु विधायकः इत्युक्तम्। तथा यदि अनुवादकः न स्यात् तर्हि अर्थवादे सृष्टिशब्दप्रयोगात् विध्यर्थवादयोः वैयधिकरण्यभ्रमः स्यात्। पश्यन्तु, अत्र अर्थवादवाक्यं किमस्ति? यथा सृष्टमेवावरुन्धे इति वाक्यं, तत्र सृष्टिपदं वर्तते। विधिवाक्ये सृष्टिः उपदधाति इति विधिवाक्यं, तत्र तु सृष्टिशब्दस्य मन्त्र अनुवादकत्वं नोच्यते चेत् उभयोः एकवाक्यता न स्यात्। यदि विधिगत सृष्टिशब्दोपि अनुवादकः एवं अर्थवादगत सृष्टिशब्दोपि चेत् तदानीम् एकवाक्यतायाः स्पष्टता भवति। तदेव वदति, तदानीम् अर्थवादे सृष्टिशब्दप्रयोगात् विध्यर्थवादयोः वैयधिकरण्यभ्रमः स्यात्। तस्मात् मन्त्रानुवादी सृष्टिशब्दः न गुणविधायकः किन्तु अर्थवादः। सृष्टिः उपदधाति इत्यत्र सृष्टिशब्दः अर्थवादः, न गुणविधायकः। एतावता कश्चन विषयः उक्तः। कः विषयः उक्तः? सृष्टिः उपदधाति इत्यत्र सृष्टिशब्दः न गुणविधायकः किन्तु अर्थवादः इत्युक्तम्। तत्र कथं सृष्टिशब्दस्य मन्त्रे प्रयोगः, 17 मन्त्रेषु अस्य शब्दस्य प्रयोगः कथं, तत्रैव इदम् अधिकरणम् उपयुक्तं भवति। प्रशंसा विधेया इति वक्तव्यं। भूमा, प्रशंसा नास्ति, अत्र भूमा इति उच्यते। कथमिति पश्यन्तु। ननु अधुना एतावता कश्चन अर्थः सम्पन्नः। कः सम्पन्नः? सृष्टिशब्देन एते मन्त्राः उच्यन्ते इति। तत्र निमित्तं किं? सृजपदघटितत्वम्। सम्यक् अस्ति वा? सृष्टिशब्दस्य एतेषु मन्त्रेषु प्रयोगः कथं क्रियते, किं निमित्तीकृत्य क्रियते इत्युक्ते सृजपदघटितत्वम् आदाय। सम्यक् अयम् अर्थः गृहीतः वा? गृहीतः। अत्र कश्चन संशयः भवति। 17 मन्त्राः वर्तन्ते, तेषु 4 मन्त्रेषु सृष्टिपदघटितत्वं नास्ति। तर्हि कथं 17सु सृष्टिः इति व्यवहारः नैव उपपद्यते किल? प्रश्नः अवगतः वा अधुना? एकवारं वदामि, पश्यन्तु। 17 मन्त्राः अस्मिन् अनुवाके वर्तन्ते। तेषु प्रथममन्त्रे अनन्तरं 16 17 अनन्तरं कुत्रापि प्रथमे
चतुर्दशे षोडशे सप्तदशे मंत्रे किं नास्ति सृज पद प्रयोगः नास्ति तत्र तर्हि परन्तु सृष्टि शब्दस्य प्रयोगः कुत्र क्रियते इत्युक्ते सप्तदशसु अपि अधुना प्रश्नः कः किं त्रयोदशसु मंत्र त्रयोदश मंत्रेषु सृजपद घटितत्वं वर्तते इति कृत्वा तेषां सृष्टिशब्देन व्यवहारः युक्तः कथम अन्येषां मंत्राणां विषये सृजपद सृष्टिपदशब्दस्य व्यवहारः युज्यते इति प्रश्नः अधुना सम्यक् अवगतः वा? नावगतः। तत्रैव भूम इत्यस्य उपयोगः अधुना प्रदर्श्यते। पश्यन्तु, ननु प्रथममन्त्रे सृजति धातुः न प्रयुक्तः। पश्यन्तु, प्रथममन्त्रः कः उक्तः? अत्रैव अस्ति, एकयास्तु वद प्रजा अधीयन्त इति वर्तते। तत्र तु सृज धातुः न उपयुक्तः, किन्तु दधाति धातुः एव उपयुक्तः वर्तते। ननु प्रथममन्त्रे सृजति धातुः न प्रयुक्तः, किन्तु दधाति धातुः प्रयुक्तः। एवमेव चतुर्दशे मन्त्रे एवं सप्तदशे षोडशे च उपान्तिकमन्त्रे च सृज धातुः नास्ति इति तत्पाठात् इत्युक्ते तत्र पाठः तथैव अस्ति इति कृत्वा अन्य चतुर्षु मन्त्रेषु सृजधातुर्नास्ति। कथं तर्हि सृष्टिशब्दस्य तत्र प्रयोगः इति प्रश्नः। उत्तरं वदति, बाढम् अङ्गीकुर्मः तथैव। तथापि द्वितीय तृतीयादिषु बहुषु मन्त्रेषु सृजति धातु प्रयोगात् भूमरूपं सादृश्यमस्ति। भूमरूपम् इत्युक्ते तत् समुदाये बहुषु मन्त्रेषु सृजपदघटितत्वं वर्तते न वा? तत् समुदाय घटकत्वम् एतेषां प्रथम चतुर्दश षोडश सप्तदश मन्त्राणाम् अपि वर्तते। तत् समुदाय घटकत्वम् अस्ति। यस्मिन् समुदाये बहुषु मन्त्रेषु सृज धातुः घटितः वर्तते, तत्रैव एतेपि मन्त्राः वर्तन्ते इति कृत्वा तेषां सर्वेषामपि सृष्टिपद व्यवहारः। अर्थः गृहीतः वा? गृहीताः। अत्र छत्रिन्यायवत् एव अत्रापि स एव न्यायस्तु समानः, परन्तु कश्चन अंशः विलक्षणः वर्तते। अत्र बाहुल्यं वर्तते। अग्रिमम् अधिकरणं यदस्ति तत्रैव छत्रिन्यायः, तत्र बाहुल्यं न भवति, अल्पत्वं भवति। तावदेव भेदः वर्तते, तावानेव भेदः। न्यायस्तु समानः, अत्र बाहुल्यं सप्तदश मन्त्रेषु त्रयोदश मन्त्रेषु किं वर्तते? सृज धातुः वर्तते, घटितः वर्तते। अग्रिमाधिकरणे तु स्वल्पत्वम् अल्पत्वं किञ्चित् आदाय लिङ्गम् इति उच्यते, तदादाय निरूप्यते। न्यायस्तु समानः, तत्र बाहुल्यं स्वल्पत्वम् इदमेव तत्र भिद्यते। यत्र सर्वाणि वाक्यानि सृष्टिशब्द, पश्यन्तु किमिति यत्र इत्युक्ते येषु मन्त्रेषु सर्वाणि वाक्यानि सृष्टिशब्दोपेतानि, तत्र यथा सृष्टिः यथा सृष्टिभूमता इत्युक्ते सृष्टिपद बाहुल्यम् इत्यर्थः। तस्मिन् अनुवाके सृष्टिपद बाहुल्यं वर्तते। तथा अत्रापि इति भूमगुणयोगेन सृष्टि संघे सृष्टिशब्द प्रयोगः। सृष्टि असृष्टि संघे तस्मिन् समुदाये सृष्टिपद घटिताः मन्त्राः अपि वर्तन्ते, तदा घटिताः, अथापि सर्वेषां सृष्टिशब्देन व्यवहारः। सम्यक् अर्थः गृहीतः वा अधुना? अहं श्लोकान् वदामि। सृष्टिः उपदधातीति ये मंत्रा सृष्टिलिङ्गकाः सृष्टि प्रकाशकाः इत्यर्थः। विधेयाः ते गुणत्वेन विधीयन्ते वा पूर्वपक्षः, वादः वा अर्थवादो वा इति संशयः। पूर्वपक्षः उच्यते गुणे विधिः, कुतः?
आख्यातेन अभिसंबन्धात् किंच आख्यातेन अभिसंबन्धोऽपि वर्तते विध्यन्तर एकवाक्यतापि नास्ति इति वदति अविध्यन्तरयो गतः एतावत्पर्यन्तं पूर्वपक्षः लिंग प्रकरण प्राप्तेः मंत्राणां विध्यसंभवात् इति सिद्धान्तः तान् अनूद्य इष्टकाधानम् इष्टकोपधानं विदध्यात् इति सिद्धान्तः तर्हि सृष्टिशब्देन किम् उच्यते स्तोष्यते यतः स्तुतिः क्रियते यथा सृष्टेः इत्यनेन अतः सृष्टिः इत्यर्थवादगीः यथा सृष्टेः इत्युक्ते सृष्टिः यथा भवति इति स्तुतिः अनया एव इष्टकया सृष्टिः क्रियते इतिवत् स्तुतिः यथा सृष्टेः इत्यनेन अतः सृष्टिः इति अर्थवादगीः यथा वा सृष्टिः भवति तद्वत् अत्र मंत्रेण उपधानं क्रियते चयनस्य सृष्टिः भवति इति स्तुतिः सृष्टिः इत्यर्थवादगीः एकयास्तुवतेत्यादौ मंत्रसंघे क्वचिन्नहि एकयास्तुवत इति अनुवाके क्वचित् नास्ति सृष्टिपदघटितत्वं नास्ति सृष्टिशब्दः नास्ति तथापि उक्तिः प्रयोगः शब्द प्रयोगः सृष्टिशब्देन भूमतः पश्यन्तु सृष्टिशब्दः क्वचिन् नहि वर्तते तथापि उक्तिः शब्द प्रयोगः भूमतः बाहुल्यात् तस्मिन् अनुवाके बहुत्र सृष्टिशब्दः वर्तते इति कृत्वा सृष्टिशब्देन व्यवहारः उक्तिः क्रियते इति अधिकरणस्य संग्रहः अस्मिन् अध्याये प्रथमाध्याये अंतिमम् अधिकरणम् इतोपि वर्तते अत्र तत्सिद्धिपेटिकायाम् अन्तिमम् अधिकरणम् अथ अष्टादशं लिंगसमवायाधिकरणम् सृष्टिवत् प्राणभृत्तत्र सादृश्यं लिंगभूमतः अत्रैकमन्त्रगो लिंगसमवायो विशिष्यते अत्र उदाहरणवाक्यं किमस्ति इत्युक्ते प्राणभृत उपदधाति इत्यत्रापि सृष्टिन्यादेन मंत्रविधि इति पूर्वपक्षः अर्थात् उपधानोद्देशेन प्राणभृत् मंत्रस्य विधानं प्राणपदघटित मंत्रस्य विनियोगः क्रियते इति पूर्वपक्षी कथयति तथा नास्ति अत्र प्राणभृत् शब्देन मंत्रः उच्यते अनूद्यते इत्यर्थः सिद्धान्तिना एवं उच्यते पश्यन्तु लिंग प्रकरण प्राप्त मंत्रानुवादेन इष्टकोपधान विधि अत्रापि लिंगेन एवं प्रकरणेन च एतेषां मंत्राणां चयनांगत्वम् अवगतम् अतः पुनर्विधानं नापेक्षते इति कृत्वा प्राणभृत् शब्देन प्राणभृत् पदघटित मंत्राः अनुद्यन्ते इति सिद्धान्तः के ते मंत्राः रेतस्यैव प्राणान् दधाति इत्यस्य वक्ष्यमाण अर्थवादस्य उपपत्तये अत्र रेतस्यैव प्राणान् ददाति इति तु अर्थवादः प्राणभृत उपदधाति इति विधिवाक्यम् अयं पुरोभुवस्तस्य प्राणो भौवायिनः इति मन्त्राः इत्यारभ्य केचन मन्त्राः पठिताः सम्यक् विविच्य ज्ञातव्यं प्राणभृत उपदधाति इति तु विधिवाक्यम् प्राणभृत् शब्देन मंत्राः अनुद्यन्ते उपधानं विधीयते तत्र अर्थवादवाक्यस्तु रेतस्यैव प्राणान् दधाति इति अर्थवादवाक्यम् मंत्राः के वर्तन्ते इत्युक्ते अयं पुरोभुवस्तस्य प्राणो भौवायिनः इत्यारभ्य मंत्राः पठिताः एकयास्तुवत इत्यारभ्य यथा तत्र मंत्राः पठिताः तद्वत् अत्र रेतस्यैव प्राणान् दधाति इत्यस्य वक्ष्यमाण अर्थवादस्य उपपत्तये प्राणभृत् शब्देन मंत्रानुवादः पूर्वत्र द्वितीयादि मंत्रेषु सृष्टिलिंगानां बाहुल्यं प्रथममन्त्रे सृष्टिपदं नासीत् एवं अनन्तरं चतुर्दशे षोडशे सप्तदशे अत्र तु पश्यन्तु इह तु प्रथममन्त्रे एव प्राणभृत् लिंगम् आम्नायते अन्यत्र नैव अस्ति एकत्रैव वर्तते इति इह तु प्रथममन्त्रे एव
प्राणभृल्लिङ्गम् आम्नायते कथम् अयं पुरो भुवस्तस्य प्राणो भौवाजिनः इति एकस्यैव मन्त्रस्य प्राणभृत्वे अपि छत्रिणो गच्छन्ति इतिवत् तत् सहचरिताः सर्वे मन्त्राः प्राणभृत् शब्देन लक्ष्यन्ते। तत्र कथं व्यवहारः सर्वेषां मन्त्राणाम् इत्युक्ते प्राणभृत् पदघटित मंत्र समुदाये व्यवहारः क्रियते। तस्मिन् समुदाये एकत्र एव प्राणभृत् शब्दः अस्ति। भेदः गृहीतः वा पूर्वाधिकरणापेक्षया अत्र किं वैलक्षण्यम् अस्ति इति? तदेव यजमानकार्यसिद्ध्यादयः गुणवृत्तिहेतवः निर्णीताः। प्रथमाधिकरणादारभ्य तत्सिद्धिपेटिकायां प्रथमाधिकरणादारभ्य यजमानकार्य सिद्ध्यादयः यजमानकार्यकारित्वम् एवं रूपेण प्राशस्त्यम् एवं रूपेण गुणवृत्तिहेतवः निर्णीताः। तर्हि अत्र लिङ्गशब्देन अल्पत्वम् उच्यते, पूर्वं भूमा इति शब्देन बाहुल्यम् उच्यते इति सम्यक् ज्ञातव्यम्। तावदेव उभयोः भेदः। तथा च उक्तं तत्सिद्धि जाति सारूप्य प्रशंसा लिंग भूमभिः। अत्र किञ्चित् विपरीतम् उक्तं, लिंग भूमभिः इति वैलक्षण्यं कृतमस्ति। पूर्वं लिंग इत्युक्तम् अनन्तरं भूमभिः इत्युक्तम्। अधिकरणरचनायां तु तथा नास्ति, भूमा आदौ वर्तते, लिंगम् अनन्तरम् अस्ति। तत्सिद्धि जाति सारूप्य प्रशंसा लिंग भूमभिः षड्भिः सर्वत्र शब्दानां गौणीवृत्तिः प्रकल्पिता। शास्त्रदीपिकास्थः श्लोकः अयं। तत्र षण्णामपि अधिकरणानां विषयः संगृहीतः वर्तते। अधिकरणे विद्यमानः श्लोकः उच्यते सृष्टिवत् पूर्वं यथा तथैव अत्रापि प्राणभृत् तत्र सादृश्यम्। प्राणभृत् सादृश्यम् इत्युक्ते तस्मिन् समुदाये प्राणभृत् पदघटित मन्त्रः कश्चन अस्ति, तदादाय समुदायस्य व्यवहारः क्रियते। सादृश्यं लिङ्गभूमतः। अत्र भूमतः भूमापेक्षया अत्र लिङ्गमेव विलक्षणं वर्तते। अत्रैकमन्त्र गोलिङ्ग समवायो विशिष्यते। अत्र एकमन्त्रगः एव, एकस्मिन्नेव मन्त्रे सः शब्दः अस्ति। अत्रैकमन्त्र गोलिङ्ग समवायो विशिष्यते। भूमतः लिङ्गं विशिष्यते, तदपेक्षया अत्र इदमेव वैलक्षण्यम् इत्यर्थः। एवं रूपेण अत्र तत्सिद्धिपेटिका समाप्यते। अत्र समापयामः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।